हरि ओम। अथ गणेशादि पंचदेवतानां मन्त्राः। ओं गणानान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वसो ममो आहमजानि गर्भधमा त्वमजासि गर्भधम्मो अम्बे अम्बिके बालिके नमानयति कश्चनो सस्यतस्वकः सुभद्रकाम् काम्बीलवासनीम् ॐ मा वायो जेते सहस्रिणो रथासस्ते वैरागैः नियुतवान् सोमपीतये घृतं घृतपावानः पिबत वसाम्बसा पावानः पिबतान्तरिक्षस्य हविरस्य स्वाहा दिशः प्रदिश आदिशो विद्दिश उद्दिशो दिग्भ्यः स्वाहा जावाङ्कषा मधुमत्यस्वेना सुनृतामति तया जज्ञमिक्षतां वास्तुस्पदे प्रतिजानी यस्मान् स्वावेशो अनोमि वो भवानः यत्वे महे प्रतितन्नोजुषस्वसन्नो भवद्विपदे सञ्चतुष्पदे ॐ रहिस्पासामाविदन्नस्वाद्वैश्वानरात् पुरा एतारमग्नेः एमेनमवृधन्नमृत्यम् अमृत्यं वैश्वानरं क्षैत्रजतया यदेवाः जोगे जोगे तवस्तरं वाजे वाजे हवामहे सखाय इन्द्रमूतये। अथ दशदिक्पालमन्त्राः। ॐ त्रातारमिन्द्र मवितारमिन्द्रगुं हवे हवे सुहवगुं शूरमिन्द्रं मौभयामिशकरं पुरुहूतमिन्द्रगुं स्वस्ति नो मघवा धात्विन्द्रः त्वन्नो अग्ने वारुणस्य विद्वान् देवस्य हेडो अवयासिष्ठाः जजिष्ठो वन्नेतामः शोषुचानो विश्वाद्वे खासि प्रमुद से प्रमुग्ध्यस्मत् स्वाहा जमायतवा मखायतवा सूर्यस्यतवा तपसे देवस्त्वा सविता मग्दानक्त पृथिव्याः सद्गुं स्प्रशस्पाहि अरचिरशिशु चिरसि तपोषि आसुन्नवन्तमजमानमिच्छति मिच्छस्तेन्नसीत्यामन्नवेहि तस्करस्य अन्यमस्मदिच्छसात इत्यानमोदे वेनिर्ऋते तुभ्यमस्तु इमां मे वारुणश्रुधी हवमद्या च मृडयो त्वामवस्युराचके आनो नियुद्भिः शतेनि भैरवरगुं सहस्रिणीभिरूपया हि जज्ञां वायो अस्मिन् सवने मातयस्वयूयं पात स्वस्तिभिः सदा नः वयगुं सोमव्रते तव मनस्तनूः विव्रताः प्रजावन्तः शशेमहि तमीशानं जगतस्तस्थुखस्पातिन्धियञ्जिन्नवमवसे हूमहि वयं पूखानु यथा वेदसामसव्रते रक्षिता पायुरदत्तः स्वस्तये ब्रह्मज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह सबुध्न्या उपमा अस्य विष्ठाः सतस्य योनिमसतश्च विवः स्यो न पृथिवीनो भवान् रक्षरा निवेशनी यच्छानः शर्मस्प्रथाः। अथ पुरुषोक्तमन्त्राः। हरिः ॐ मा सहस्रशीरेखा पुरुखः सहस्राक्षः सहस्रपातो स भूमिगुं सर्वात् स्मृतवात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृततुष्येषानो जदन्ये नातिरोहति एतावान् समहिमातु जायांश्च पूरुखः पादोस्य विश्वा भूतानि त्रिपादस्या मृतं दिवि त्रिपादूर्ध्व उदयित् पुरुखः पादोस्येह भवत् पुनः ततो विघ्नं विक्रामशासना
न शने अभि ततो विराड जायत विराजो अधिपूरुखः स जातो अत्यर्च्यत पश्चात् भूमिमधु पुरः तस्माद्यज्ञात् सर्वहूताः सम्भृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्मादजायतो तस्मादश्वा अजायन्त ये के चोभया ततः गावोह जज्ञिरे तस्मात्तस्माज्जाता अजावयः तं जज्ञं बारहिक प्रोक्षन्न पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखश्च ये यत्पुरुखं व्यददुः कथिताभ्यकल्पयन्न मुखं किं स्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहु राजन्यः कृतः ऊरु तदस्य यद्वैश्यः तद्व्यागुं शूद्रो अजायतो चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायतो श्रोत्राद्वाजुश्च प्राणश्च मुखा दग्निरजायतो नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रात्तथा लोकान् अकल्पयन्न जत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासि दाज्यं ग्रीष्म इदमः शरदभिः सप्तास्यासन्न परिधयश्रीः सप्तासामिदाः कृताः देवा यद्यज्ञन्तन्नवाना अवद्रन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्मा प्रथमान्यासन्नो ते हनाकं महिमानः सचन्त यत्र पूरवे साध्याः सन्ति देवाः। हरिः ओं तत्सद्लालियाल चरणार्पणमस्तु। यदक्षरपदमभ्रष्टं मात्राहीनं तु यद्भवेत् सर्वं क्षम्यतां देव प्रसीद परमेश्वरो।